कादम्बरी सुकनाशोपदेशः एवं समतिक्रामत्सु केषुचित् दिवसेषु राजा चन्द्रापीडस्य यौवराज्याभिषेकं चिकीर्षुः। प्रतिहारारूपकरणं संहारसंग्रहार्थमादिदेश समुपस्थित यौवराज्याभिषेकञ्च तं कदाचिद्दर्शनार्थमागतमारूढ विनयमपि विनीतमिच्छन् कर्तुं शुकनासः समुपस्थित यौवन राज्याभिषेकञ्च तं कदाचिद् दर्शनार्थमागतमारूढ विनयमपि विनीतमिच्छन् कर्तुं शुकनासः सविस्तरमुवाच। तात चन्द्रापीड वेदितव्यस्य अधीत सर्वशास्त्रस्य ते नाल्पमप्युपदेष्टव्यमस्ति केवलञ्च निसर्गत एव आभानुभेद्यं लोकच्छेद्यं प्रदीपप्रभापनेयम् अतिगहनं तमो यौवनप्रभवम्। तमो यौवनप्रभवम् अपरिणामोपशमो दारुणो लक्ष्मीमदः कष्टमनञ्जनं वर्ति साध्यमपरम् ऐश्वर्यतिमिरान्धत्वम् अशिशिरोपचारहार्यो अतितीव्रः दर्पदाहज्वरोष्मा सततं मूलमन्त्रशम्यः विषमो विषयविषास्वादमोहः नित्यं स्नानशौचबाध्यः बलवान् रागमलावलेपः अजस्त्र मच्छापवसानप्रबोध घोरा च राज्यसुखसन्निपातनिद्रा भवति इत्यतः विस्तरेणा विधीयसे गर्भेश्वर त्वं भिनव यौवनत्वं प्रतिरूपत्वममानुष शक्तित्वञ्चेति महतीयं खल्वनर्थपरम्परा सर्वाविनयानामेकैकमप्येषामायतनं किमुत्समवायः। यौवनारम्भे च प्रायः शास्त्रजलप्रक्षालन निर्मलापि कालुष्यमुपयाति बुद्धिः अनुज्झितधवलतापि सरागैव भवति यूनां दृष्टिः। अपहरति च वात्यैव शुष्कपत्रं समुद्भूतरजोश्रान्तिरतिदूरम्
आत्मेच्छया यौवनसमये पुरुषं प्रकृतिः इन्द्रियहरिणहारिणी च सततमति दुरन्तेयमुपभोग मृगतृष्णिका नवयौवनकषायितात्मनश्च सलिलानीव तानेव विषयस्वरूपाण्यास्वाद्यमानानि मधुरतराण्यापतन्ति मनसः नाशयति च दिग्मोह इवोन्मागप्रवर्तकः पुरुषमत्यासङ्गो विषयेषु भवादृशा एव भवन्ति भाजनानि उपदेशानाम् अपगतमले हि मनसि स्फटिकमणाविव रजनिकरगभस्तयो विशन्ति सुखेन उपदेशगुणाः गुरुवचनममलमपि सलिलमिव महदुपजनयति श्रवणस्थितं शूलं भव्यस्य इतरस्य तु कर्ण इव शङ्खाभरण माननशोभा समुदयमधिकतरमुपजनयति हरति च सकलम् अतिमलिनमप्यन्धकारमिव दोषजातं प्रदोषशमयनिशाकर इव गुरूपदेशः प्रशमहेतुर्वयः परिणाम इव पलितरूपेण शिरसि ममलीकुर्वन् गुणरूपेण तदेव परिणामयति अयमेव चानास्वादितविषयरसस्य ते काल उपदेशस्य कुसुमसरसरप्रहार जर्जरिते हि हृदये जलमिव गलत्युपदिष्टम् चन्दनप्रभवो न दहति चन्दनप्रभवो न दहति किमनलः किं वा प्रशमहेतुनापि च प्रचण्डतरी भवति वडवा नलो वारिणा गुरु उपदेशस्य नाम पुरुषाणामखिलमलप्रशालन क्षमं जलं स्नानम् अनुपजातफलितादिवैरूप्यमजरं बद्धत्वम् अनारोपितमेधोदोषं गुरुकर्णम् अशुवर्णविरचनं ग्राम्यं कर्णाभरम् अतीतज्योतिरालोकः नोद्वेगकरः प्रजागरः विशेषेण राज्ञां विरला हि तेषामुपदेष्टारः प्रतिशब्दक इव राजवचनमनुगच्छति जनो भयात् उद्दाम दर्पस्ववयोस्थगमनः
युस्थगित श्रवण विवराश्चोपदिश्यमानमपि तेन शृण्वन्तो अपि च निमीलितेनावधीरयन्तः खेदयन्ति हितोपदेशदायिनी गुरून्। अहंकार दाह ज्वर मूर्छांधकारिता विह्वला हि राज प्रकृति अलीकाभिमानोन्मादकारिणी धनानि राज्य विकार तंद्रा प्रदालाद लक्ष्मी। आलोकयतु तावत् कल्याणाभिनिवेशी लक्ष्मीमेव प्रथमम्। इयं हि शुभट्खड्गमण्डलोत्प्लवन बिभ्रमरी लक्ष्मीः क्षीरसागरात् पल्लवेभ्यो रागरु इन्दुशकलादेकान्तवक्रताम् उच्चैस्रवश्चञ्चलतां कालकूटान्मोहशक्तिं मदिराया मदं कौस्तुभमणे रतिनैष्ठुर्यम् इत्येतानि सहवासपरिचय वशादिरह विनोदचिह्नानि गृही त्वेवोद्गता। न ह्येवंविधं परं परिचितमिह जगति किञ्चिदस्ति यथेयं नार्या लब्धापि खलु दुःखेन परिपाल्यते दृढगुणपाशछन्दान् निष्पन्दीकृतापि। नश्यति उद्दाम दर्पभट्ट सहस्र लोल्लासिताशिलतापपञ्जर विधृताप्यपक्रामति मदजल दुर्दिनान्धकारग जघटित घनघटा परिपालितापि प्रपलायते। न परिचयं रक्षति नाभिजनमीक्षते न रूपमालोकयते न कुलक्रमं नुवर्तते न शीलं पश्यति न वैदग्ध्यं गणयति न श्रुतमाकर्णयति न धर्मं नुरुध्यते न त्यागमाद्रियते न विशेषज्ञताम् विचारयति नाचारं पालयति न सत्यं बोध्यते न लक्षणं प्रमाणीकरोति गन्धर्वनगरलेखेव पश्यत एव नश्यति। अद्यपि आरूढ़मन्दर परिवर्तावर्त भ्रान्तिजनित संस्कारेव परिभ्रमति कमलिनी संचरण व्यतिकर लग्नन लिननालकण्ठकक्षतेव न किञ्चिदपि निर्भरमाबध्नाति पदम्।
अतिप्रयत्न विधृतापि परमेश्वर ग्रहेषु विविध विविधगन्धक जगण्डमधुपानमत्तेव परिस्खलति पारुष्यमिवोपशिक्षितुं सिधारासु निवसति। विश्वरूपत्वमिव गृहीतुमाश्रिता नारायणमूर्तिम् अप्रत्ययबहुला च दिवसान्तकमलमिव समुपचितमूलदण्डकोशमण्डलमपि मुञ्चति भुभुजम्। लेतेव विटपकानध्यारोहति गङ्गे च वसुजनन्यपि तरङ्गबुद्बुद् चञ्चला दिवसकरगतित्रिव प्रकटित विविधसङ्क्रान्ति पातालगुहेव तमो बहुला। हिडिम्बेव भीम सहसैकहार्य हृदया प्राव्रडे वाचिरद्युतिकारिणि दुष्टपिशाचीव दर्शितानेकपुरुषोच्छाया स्वल्प सत्त्वमुन्मत्तीकरोति। सरस्वती परिगृहीतमीश्वर्यैव नालिङ्गति तनं गुणवन्तं पवित्रमिव न स्पृशति उदारसत्त्वममङ्गलमिव न बहुमन्यते सुजनं निमित्तमिव न पश्यति। अभिजातमिहिमिव लङ्घयति शूरं कण्टकमिव परिहरति दातारं दुःखशुक्नमिव न स्मरति विनीतं पातकमिव नोपसर्पति मनस्विन मुन्मत्तमिवोपहसति। परस्परविरुद्धञ्चेन्द्रजालमिव दर्शयन्ती प्रकटति जगति निजं चरितं तथा हि। सततम् ऊष्माणमारोपयन्त्यति जाड्यमुपजनयति उन्नतिमादधाना अपि नीचस्वभावतामाविष्करोति। तोयराशिशम्भवापि तृष्णां संवर्धयति ईश्वरतां दधानापि अशिव प्रकृतित्वमातनोति बलोपचयमाहरन्त्यपि लघिमान् मापादयति। अमृतसहोदरापि कटुविपाका विग्रहवत्यपि अप्रत्यक्षदर्शना पुरुषोत्तममरतापि खलजना प्रिया रेणुमयीव स्वच्छमपि कलुषीकरोति यथा यथा चेयं चपला दीप्यते तथा तथा दीपशिखेव कज्जलं नीलमेव कर्म केवल मुद्मति तथा हि। इयं संवर्धनवारिधारा तृष्णाविषवल्लीनां व्याधगीतिरिन्द्रिय मृगाणां परामर्शधूमलेखा सच्चरितचित्राणां
विभ्रमशय्या मोहदीर्घनिद्राणां निवास जीर्णबलभिः धनमदपिशाचिकानां तिमिरोद्गतिः शास्त्रदष्टीनाम्। पुरः पताका शर्वाभिनयानाम् उत्पत्ति निम्नगा क्रोधावेग्रग्राहाणाम् आपानभूमिः विषयमधूनां सङ्गीतशाला भ्रूविकारनाट्यानाम् आवासदिरी दोषाशी विषाणाम्। उत्सारणवेत्रलता सत्पुरुषव्यवहाराणाम् अकालप्रावृट् गुणकलहंसकानां विसर्पणभूमिर्लोकापवादविस्फोटकानाम्। प्रस्तावना कपटनाटकस्य कदलिका कामकारिणः वध्यशाला साधु भावस्य राहुजिह्वा धर्मेन्दुमण्डलस्य। नहि तं पश्यामि यो ह्यपरिचित यान निर्भरमुपगूढः यो वा न विप्रलब्धः यतो हि नियतमियमालेख्य गतापि चलति पुस्तमय्यपि इन्द्रजालमाचरति उत्कीर्णापि विप्रलभते श्रुतापि अभिसन्धत्ते चिन्तितापि वञ्चयति। एवं विद्यापि चानया दुराचारया कथमपि दैववशेन परिगृहीताः विक्लवाः भवन्ति राजानः शर्वा विनयाधिष्ठान तांच गच्छति तथा हि अभिषेकसमये एवैषां मङ्गलकलशजलैरिव प्रक्षाल्यते दाक्षिण्यम् अग्निकार्यधूमेनैव मलिनीक्रियते हृदयं पुरोहितकुशाग्रसम्मार्जनीभिर्वापनीयते क्षान्तिः उष्णीष पट्टबन्धेनेवावच्छाद्यते जरागमनस्मरणम् आतपत्रमण्डलेनेवापवार्यते परलोकदर्शनं चामरपवनैरिवापह्रियते सत्यवादिता वेत्र दण्डैरिवोत्सार्यन्ते गुणाः जयशब्दकलकलैरिव तिरस्क्रियन्ते साधुवादाः ध्वजपटपल्लवैरिव मृषा परामृश्यते यशः। केचित् श्रम्भशिथिलशकुनि गलपुटचपलाभिः खदेतोन्मेष मुहूर्तमनोहराभिर्मनस्वी सृजनगर्हिताभिः सम्पद्भिः प्रलोभ्यमानाः धनलवणाभावलेपविस्मृत जन्मानो अनेकदोषोपचित्तेन दुष्टास्रजेव रागावेशेन बाध्यमाना विविधविषयग्रासलालसैः
पञ्चभिरप्यनेकसहस्रसङ्ख्यैरिवेन्द्रियैरायास्यमानाः चञ्चलतया लब्धप्रसरणेन एके नापि सहस्रता मिवोपगतेन मनसा आकुलीक्रियमाणा विह्वलतामुपयान्ति। ग्रहैरिव गृह्यन्ते भूतैरिवाभिभूयन्ते मन्त्रैरिवावेश्यन्ते सत्त्वैरिवावष्टभ्यन्ते वायुनैव विडम्ब्यन्ते पिशाचैरिव ग्रस्यन्ते। मदनशरैर्मर्माहता इव मुखभङ्ग सहस्राणि कुर्वते धनुष्मणा पच्यमाना इव विचेष्टन्ते गाढप्रहाराद्राहता इव अङ्गानि न धारयन्ति। कुलीरा इव तिर्यक् परिभ्रमन्ति अधर्मभग्नगतयः पङ्गव इव परेण सञ्चार्यन्ते मृषावादविषविपाकसञ्जातमखरोगाः इवा ते त्रिकृच्छे चेण जल्पन्ति। सप्तच्छदतरव इव कुसुमरजो विकारैरासन्न वर्तितां शिरः शूलमत्पादयन्ति आसन्नमृत्यव इव बन्धुजनमपि नाभिजानन्ति। उत्कुपितलोचना इव तेजस्विनो नेक्षन्ते कालद्रष्टा इव महामन्त्रैरपि न प्रतिबुध्यन्ते जातुषाभरणानीव शोष्माणं न सहयन्ते। दुष्टवारणा इव महामानस्तम्भ निश्चलीकृताः न ग्रहणन्त्युपदेशं तृष्णाविषमूर्छिताः कनकमयमिव सर्वं पश्यन्ति। ईशव इव पानवर्धित तैक्षण्याः परप्रेरिताः विनाशयन्ति दूरस्थितान्यपि फलानीव दण्डविक्षेपैर्महाकुलानि शातयन्ति। अकालकुसुमप्रसवा इव मनोहरा कृतयोऽपि लोकविनाशहेतवः शमशानाग्नय इवातिरौद्रभूतयः तैमिरिका इवादूरदर्शिनः। उपसृष्टा इव क्षुधातिष्ठितभवनाः श्रूयमाणा अपि प्रेतपटः इवोद्वेजयन्ति चिन्त्यमाना अपि महापातकाध्यवसाया इवोपद्रवमुपजनयन्ति।
अनुदिव अनुदिवस अनुदिवसमापूर्यमाणाः पापे निवाद्या पापे निवाद्मात् मूर्तयो भवन्ति तवस्थाञ्च अपरे तु स्वार्थनिष्पादन परैर्धनपिशित ग्रासग्रधैरास्थानलिना बकैः द्यूतं विनोद इति परदाराभिगमनं वैदग्ध्यमिति मृगयाश्रम इति पानं विलास इति प्रमत्तता शौर्यमिति स्वदारपरित्यागः अव्यसनितेति गुरुवचनावधीरणमपर प्रणेयत्वमिति अजितभृत्यता सुखोपसेव्यत्वमिति नृत्यगीतवाद्यवेश्याभिषक्तिः रसिकतेति महापराधानाकरणं महानुभावतेति परिभवसहत्वं शमेति स्वच्छन्दता प्रभुत्वमिति देवावमाननं महासत्त्वतेति वन्दिजनख्यातिः यशः इति तरलता उत्साह इति अविशेषज्ञता अपक्षपातित्वमिति दोषानपि गणपक्षमध्यारोपयद्भिरन्तः स्वयमपि विहस्दिभिः प्रतारणकुशलैर्धूर्तैर्मानुषोचिताभिः स्तुतिभिः प्रतार्यमाणा वित्तमदमत्तचित्ता निःश्वेतनया तथैवेत्यात्मन्यारोपपितालीकाभिमानाः मर्त्यधर्माणोऽपि दिव्यांशवतीर्णमिव सदैव तमिवातिमानुषमात्मानमुत्प्रेक्षमाणाः प्रारब्धदिव्योचितचेष्टानुभावाः सर्वजनस्यैपहास्यतामुपयान्ति आत्मविडम्बनाश्चानुजीविना जनेन क्रियमाणं भिनन्दति मनसा देवताध्यारोपण प्रतारणा सम्भूत सम्भावनो हताश्चान्तः प्रविष्टा परभुजद्वयमिवात्मबाहुयुगलं सम्भावयन्ति त्वगन्तरिति तृतीयलोचनं स्वललाट माशकन्ते दर्शनप्रदानपि अनुग्रहं गणयन्ति दृष्टिपातमपि उपकारपक्षे स्थापयन्ति सम्भाषणमपि संविभागमध्ये कुर्वन्ति आज्ञामपि वरप्रदानं मन्यते स्पर्शमपि पावनमाकलयन्ति मिथ्यामाहात्म्य गर्वनिर्भराश्च न प्रणमन्ति देवताभ्यः न पूजयन्ति द्विजातीन् न मानयन्ति मान्यान् नार्चन्त्यर्चनीयान् नाभिवादयन्त्यभिवादनार्हान् नाभ्युत्तिष्ठन्ति गुरून्
अनर्थ अनर्थकायासान्तरित विषयोपभोगयु सुखमित्युपहसन्ति विद्वज्जनं जरा वैक्लव्य प्रलपितमिति पश्यन्ति वृद्धजनोपदेशम् आत्मप्रज्ञापरिभव इत्यशूयन्ति सचिवोपदेशाय कुप्यन्ति हितवादिने सर्वथा तमभिनन्दन्ति तमालपन्ति तं पार्श्वे कुर्वन्ति तं संवर्धयन्ति तेन सह सुखं वतिष्ठन्ते तस्मै ददति तं मित्रतामुपनयन्ति तस्य वचनं शृण्वन्ति तत्र वर्षन्ति तं बहुमन्यते ततामापादयन्ति यो अहर्निश मनवरत मुपरचित चिताञ्जलिधर जलिरधिदैवतमिव विगतान्य कर्तव्यः स्तौति यो वा महात्म्यमुद्भावयति किं वा तेषां साम्प्रतम् एषा मति नसंस प्रायोपवेशनिर्घृणं कौटिल्यशास्त्रप्रमाणम् अभिचार क्रूरैकप्रकृतयः पुरोधशो गुरवः पराभिसन्धानपरा मन्त्रिण उपदेष्टारः नरपतिसहस्रभुक्तोज्झितायां लक्ष्म्यामासक्ति मारणात्मकेषु शास्त्रेषु अभियोगः हृदयानुरक्ताः भ्रातरः उच्छेद्याः तदेवं प्राये अति कुटिलकष्टचेष्टा सहस्रदारुणे राज्यतन्त्रे अस्मिन् महामोहान्धकारिणि च यौवने कुमार तथा प्रयतेथाः यथा नोपहस्यसे जनैः न निन्द्यते साधुभिः न धिक्रियते गुरुभिः नोपलभ्यसे सुहृद्भिः न शोच्यसे विद्वद्भिः यथा च न प्रकाश्यसे विटैः न प्रहस्यसे कुशलैः न स्वाद्यसे भुजङ्गैः नावलुप्यसे सेवकवृकैः न वञ्चसे धूर्तैः न प्रलोभ्यसे वनिताभिः न विडम्ब्यसे लक्ष्म्या न नर्त्यसे मदेन नोन्मत्ती क्रियसे मदनेन न क्षिप्यसे निविषयी नावकृष्यसे रागेण नापहृष्यसे सुखेन कामं भवान् प्रकृत्यैव धीरः पित्रा च महता प्रयत्नेन समारोपितसंस्कारः तरलहृदयं प्रति बुद्धिश्च मदयन्ति धनानि तथापि भवद्गुणसन्तोषो मामेव मुखरीकृतवान् इदमेव च पुनरभिधीयसे विद्वांसमपि सचेतनमपि महासत्त्वमपि अभिजातमपि धीरमपि प्रयत्नवन्तमपि पुरुषमियं दुर्विनीतां खलीकरोति लक्ष्मीरिति सर्वथा कल्याणैः पित्रा क्रियमाणानुभवतु भवान्नवयो
भवान्नवयोवराज्याभिषेकमङ्गलं कुलक्रमागता मुद्यः पूर्वपुरुषैरूढां ध्रुवं धुरम् अवनमय दुषितां शिरांसि उन्नमय स्वबन्धुवर्गम् अभिषेकानन्तरं च प्रारब्धदिग्विजयः परिभ्रमन् विजितामपि इव पित्रा सप्तद्वीपभूषणां पुनर्विजयस्व वसुन्धराम्। अयं च ते कालः प्रतापमारोपयितुम् आरूढप्रतापो हि राजा त्रैलोक्यदर्शीव सिद्धादेशो भवति इत्येतावद्विधायोपशशाम् उपशान्तवचसि सुखनासे चन्द्रापीडस्ताभिर्मलाभिः उपदेशवाग्भिः प्रक्षालित इव उन्मीलित इव सक्षीकृत इव निर्मृष्टम् इव अभिषिक्त इव अभिलिप्त इव अलङ्कृत इव पवित्रीकृत इव उद्भाषित इव प्रीतहृदयो मुहूर्तं स्थित्वा स्वभवनमाजगाम। धन्यवाद।